श्रीभुवनेश्वरी अष्टोत्तरशतनाम स्तोत्रम्। ईश्वर उवाच। ॐ महासम्मोहिनी देवी सुन्दरी भुवनेश्वरी एकाक्षरी एकमन्त्री एकाकी लोकनायिका एकरूपा महारूपा स्थूलसूक्ष्मशरीरिणी बीजरूपा महाशक्तिः संग्रामे जयवर्धिनी महारतिर्महाशक्तिर्योगिनी पापनाशिनी अष्टसिद्धिः कलारूपा वैष्णवी भद्रकालिका भक्तिप्रिया महादेवी हरिब्रह्मादिरूपिणी शिवरूपी विष्णुरूपी कालरूपी सुखासिनी पुराणी पुण्यरूपा च पार्वती पुण्यवर्धिनी रुद्राणी पार्वतीन्द्राणी शङ्करार्धशरीरिणी नारायणी महादेवी महिषी सर्वमङ्गला अकारादिक्षकारान्ता ह्यष्टात्रिंशत्कलाधरी सप्तमा त्रिगुणा नारी शरीरोत्पत्तिकारिणी आकल्पान्तकलाव्यापी सृष्टिसंहारकारिणी सर्वशक्तिर्महाशक्तिः शर्वाणी परमेश्वरी हृल्लेखा भुवना देवी महाकविपरायणा इच्छाज्ञानक्रियारूपा अणिमादिगुणाष्टका नमः शिवायै शान्तायै शाङ्करी भुवनेश्वरी वेदवेदाङ्गरूपा च अतिसूक्ष्मा शरीरिणी कालज्ञानी शिवज्ञानी शैवधर्मपरायणा कालान्तरी कालरूपी संज्ञाना प्राणधारिणी खड्गश्रेष्ठा च खट्वाङ्गी त्रिशूलवरधारिणी अरूपा बहुरूपा च नायिका लोकवश्यगा अभया लोकरक्षा च पिनाकी नागधारिणी वज्रशक्तिर्महाशक्तिः पाशतोमरधारिणी अष्टादशभुजा देवी हृल्लेखा भुवना तथा खड्गधारी महारूपा सोमसूर्याग्निमध्यगा एवं शताष्टकं नाम स्तोत्रं रमणभाषितं सर्वपापप्रशमनं सर्वारिष्टनिवारणं सर्वशत्रुक्षयकरं सदा विजयवर्धनम् आयुष्करं पुष्टिकरं रक्षाकरं यशस्करम् अमराधिपदैश्वर्य ममत्वांशकलापहम्। ईश्वर उवाच। ॐ महासम्मोहिनी देवी सुन्दरी भुवनेश्वरी एकाक्षरी एकमन्त्री एकाकी लोकनायिका एकरूपा महारूपा स्थूलसूक्ष्मशरीरिणी बीजरूपा महाशक्तिः संग्रामे जयवर्धिनी महारतिर्महाशक्तिर्योगिनी पापनाशिनी अष्टसिद्धिः कलारूपा वैष्णवी भद्रकालिका भक्तिप्रिया महादेवी हरिब्रह्मादिरूपिणी शिवरूपी विष्णुरूपी कालरूपी सुखासिनी पुराणी पुण्यरूपा च पार्वती पुण्यवर्धिनी रुद्राणी पार्वतीन्द्राणी शङ्करार्धशरीरिणी नारायणी महादेवी महिषी सर्वमङ्गला अकारादिक्षकारान्ता ह्यष्टात्रिंशत्कलाधरी सप्तमा त्रिगुणा नारी शरीरोत्पत्तिकारिणी आकल्पान्तकलाव्यापी। सृष्टिसंहारकारिणी। सर्वशक्तिर्महाशक्तिः शर्वाणी परमेश्वरी। हृल्लेखा भुवना देवी महाकविपरायणा। इच्छाज्ञानक्रियारूपा अणिमादिगुणाष्टका। नमः शिवायै शान्तायै शाङ्करी भुवनेश्वरी। वेदवेदाङ्गरूपा च अतिसूक्ष्मा शरीरिणी। कालज्ञानी शिवज्ञानी शैवधर्मपरायणा। कालान्तरी कालरूपे संज्ञाना प्राणधारिणी। खड्गश्रेष्ठा च खट्वाङ्गे त्रिशूलवरधारिणी। अरूपा बहुरूपा च नायिका लोकवश्यगा। अभया लोकरक्षा च पिनाके नागधारिणी। वज्रशक्तिर्महाशक्तिः पाशतोमरधारिणी। अष्टादशभुजा देवी हृल्लेखा भुवना तथा। खड्गधारी महारूपा सोमसूर्याग्निमध्यगा। एवं शताष्टकं नाम स्तोत्रं रमणभाषितं। सर्वपापप्रशमनं सर्वारिष्टनिवारणं सर्वशत्रुक्षयकरं सदा विजयवर्धनम्। आयुष्करं पुष्टिकरं रक्षाकरं यशस्करम्। अमराधिपदैश्वर्य ममत्वांशकलापहम्। ईश्वर उवाच। ॐ महासम्मोहिनी देवी सुन्दरी भुवनेश्वरी। एकाक्षरी एकमन्त्रे एकाकी लोकनायिका। एकरूपा महारूपा स्थूलसूक्ष्मशरीरिणी। बीजरूपा महाशक्तिः संग्रामे जयवर्धिनी। महारतिर्महाशक्तिर्योगिनी पापनाशिनी। अष्टसिद्धिः कलारूपा वैष्णवी भद्रकालिका। भक्तिप्रिया महादेवी हरिब्रह्मादिरूपिणी। शिवरूपी विष्णुरूपी कालरूपी सुखासिनी। पुराणी पुण्यरूपा च पार्वती पुण्यवर्धिनी। रुद्राणी पार्वतीन्द्राणी शङ्करार्धशरीरिणी। नारायणी महादेवी महिषे सर्वमङ्गला। अकारादिक्षकारान्ता ह्यष्टात्रिंशत्कलाधरी। सप्तमा त्रिगुणा नारी शरीरोत्पत्तिकारिणी। आकल्पान्तकलाव्यापी सृष्टिसंहारकारिणी। सर्वशक्तिर्महाशक्तिः शर्वाणी परमेश्वरी। हृल्लेखा भुवना देवी महाकविपरायणा। इच्छाज्ञानक्रियारूपा अणिमादिगुणाष्टका। नमः शिवायै शान्तायै शाङ्करी भुवनेश्वरी। वेदवेदाङ्गरूपा च अतिसूक्ष्मा शरीरिणी। कालज्ञानी शिवज्ञानी शैवधर्मपरायणा। कालान्तरी कालरूपे संज्ञाना प्राणधारिणी। खड्गश्रेष्ठा च खट्वाङ्गे त्रिशूलवरधारिणी। अरूपा बहुरूपा च नायिका लोकवश्यगा। अभया लोकरक्षा च पिनाके नागधारिणी। वज्रशक्तिर्महाशक्तिः पाशतोमरधारिणी। अष्टादशभुजा देवी हृल्लेखा भुवना तथा। खड्गधारी महारूपा सोमसूर्याग्निमध्यगा। एवं शताष्टकं नाम स्तोत्रं रमणभाषितं। सर्वपापप्रशमनं। सर्वारिष्टनिवारणं सर्वशत्रुक्षयकरं सदा विजयवर्धनम् आयुष्करं पुष्टिकरं रक्षाकरं यशस्करम् अमराधिपदैश्वर्य ममत्वांशकलापहम्। ईश्वर उवाच। ॐ महासम्मोहिनी देवी सुन्दरी भुवनेश्वरी एकाक्षरी एकमन्त्रे एकाकी लोकनायिका एकरूपा महारूपा स्थूलसूक्ष्मशरीरिणी बीजरूपा महाशक्तिः संग्रामे जयवर्धिनी महारतिर्महाशक्तिर्योगिनी पापनाशिनी अष्टसिद्धिः कलारूपा वैष्णवी भद्रकालिका भक्तिप्रिया महादेवी हरिब्रह्मादिरूपिणी शिवरूपी विष्णुरूपी कालरूपी सुखासिनी पुराणी पुण्यरूपा च पार्वती पुण्यवर्धिनी रुद्राणी पार्वतीन्द्राणी शङ्करार्धशरीरिणी नारायणी महादेवी महिषी सर्वमङ्गला अकारादिक्षकारान्ता ह्यष्टात्रिंशत्कलाधरी सप्तमा त्रिगुणा नारी शरीरोत्पत्तिकारिणी आकल्पान्तकलाव्यापी सृष्टिसंहारकारिणी सर्वशक्तिर्महाशक्तिः शर्वाणी परमेश्वरी हृल्लेखा भुवना देवी महाकविपरायणा इच्छाज्ञानक्रियारूपा अणिमादिगुणाष्टका नमः शिवायै शान्तायै शाङ्करी भुवनेश्वरी वेदवेदाङ्गरूपा च अतिसूक्ष्मा शरीरिणी कालज्ञानी शिवज्ञानी शैवधर्मपरायणा कालान्तरी कालरूपे संज्ञाना प्राणधारिणी खड्गश्रेष्ठा च खट्वाङ्गी त्रिशूलवरधारिणी अरूपा बहुरूपा च नायिका लोकवश्यगा अभया लोकरक्षा च पिनाकी नागधारिणी वज्रशक्तिर्महाशक्तिः पाशतोमरधारिणी अष्टादशभुजा देवी हृल्लेखा भुवना तथा खड्गधारी महारूपा सोमसूर्याग्निमध्यगा एवं शताष्टकं नाम स्तोत्रं रमणभाषितं सर्वपापप्रशमनं सर्वारिष्टनिवारणं सर्वशत्रुक्षयकरं सदा विजयवर्धनम् आयुष्करं पुष्टिकरं रक्षाकरं यशस्करम् अमराधिपदैश्वर्य ममत्वांशकलापहम्। ईश्वर उवाच। ॐ महासम्मोहिनी देवी सुन्दरी भुवनेश्वरी एकाक्षरी एकमन्त्रे एकाकी लोकनायिका एकरूपा महारूपा स्थूलसूक्ष्मशरीरिणी बीजरूपा महाशक्तिः संग्रामे जयवर्धिनी महारतिर्महाशक्तिर्योगिनी पापनाशिनी अष्टसिद्धिः कलारूपा वैष्णवी भद्रकालिका भक्तिप्रिया महादेवी हरिब्रह्मादिरूपिणी शिवरूपी विष्णुरूपी कालरूपी सुखासिनी पुराणी पुण्यरूपा च पार्वती पुण्यवर्धिनी रुद्राणी पार्वतीन्द्राणी शङ्करार्धशरीरिणी नारायणी महादेवी महिषी सर्वमङ्गला। अकारादिक्षकारान्ता ह्यष्टात्रिंशत्कलाधरी। सप्तमा त्रिगुणा नारी शरीरोत्पत्तिकारिणी। आकल्पान्तकलाव्यापी सृष्टिसंहारकारिणी। सर्वशक्तिर्महाशक्तिः शर्वाणी परमेश्वरी। हृल्लेखा भुवना देवी महाकविपरायणा। इच्छाज्ञानक्रियारूपा अणिमादिगुणाष्टका। नमः शिवायै शान्तायै शाङ्करी भुवनेश्वरी। वेदवेदाङ्गरूपा च अतिसूक्ष्मा शरीरिणी। कालज्ञानी शिवज्ञानी शैवधर्मपरायणा। कालान्तरी कालरूपी संज्ञाना प्राणधारिणी। खड्गश्रेष्ठा च खट्वाङ्गी त्रिशूलवरधारिणी। अरूपा बहुरूपा च नायिका लोकवश्यगा। अभया लोकरक्षा च पिनाकी नागधारिणी। वज्रशक्तिर्महाशक्तिः पाशतोमरधारिणी। अष्टादशभुजा देवी हृल्लेखा भुवना तथा। खड्गधारी महारूपा सोमसूर्याग्निमध्यगा। एवं शताष्टकं नाम स्तोत्रं रमणभाषितं। सर्वपापप्रशमनं सर्वारिष्टनिवारणं सर्वशत्रुक्षयकरं सदा विजयवर्धनम्। आयुष्करं पुष्टिकरं रक्षाकरं यशस्करम्। अमरादिपदैश्वर्य ममत्वांशकलापहम्। ईश्वर उवाच। ॐ महासम्मोहिनी देवी सुन्दरी भुवनेश्वरी। एकाक्षरी एकमन्त्रे एकाकी लोकनायिका। एकरूपा महारूपा स्थूलसूक्ष्मशरीरिणी। बीजरूपा महाशक्तिः संग्रामे जयवर्धिनी। महारतिर्महाशक्तिर्योगिनी पापनाशिनी। अष्टसिद्धिः कलारूपा वैष्णवी भद्रकालिका। भक्तिप्रिया महादेवी हरिब्रह्मादिरूपिणी। शिवरूपी विष्णुरूपी कालरूपी सुखासिनी। पुराणी पुण्यरूपा च पार्वती पुण्यवर्धिनी। रुद्राणी पार्वतीन्द्राणी शङ्करार्धशरीरिणी। नारायणी महादेवी महिषी सर्वमङ्गला। अकारादिक्षकारान्ता ह्यष्टात्रिंशत्कलाधरी। सप्तमा त्रिगुणा नारी शरीरोत्पत्तिकारिणी। आकल्पान्तकलाव्यापी सृष्टिसंहारकारिणी। सर्वशक्तिर्महाशक्तिः शर्वाणी परमेश्वरी। हृल्लेखा भुवना देवी महाकविपरायणा। इच्छाज्ञानक्रियारूपा अणिमादिगुणाष्टका। नमः शिवायै शान्तायै शाङ्करी भुवनेश्वरी। वेदवेदाङ्गरूपा च अतिसूक्ष्मा शरीरिणी। कालज्ञानी शिवज्ञानी शैवधर्मपरायणा। कालान्तरी कालरूपी संज्ञाना प्राणधारिणी। खड्गश्रेष्ठा च खट्वाङ्गी त्रिशूलवरधारिणी। अरूपा बहुरूपा च नायिका लोकवश्यगा। अभया लोकरक्षा च पिनाकी नागधारिणी। वज्रशक्तिर्महाशक्तिः पाशतोमरधारिणी। अष्टादशभुजा देवी हृल्लेखा भुवना तथा। खड्गधारी महारूपा सोमसूर्याग्निमध्यगा। एवं शताष्टकं नाम स्तोत्रं रमणभाषितं सर्वपापप्रशमनं सर्वारिष्टनिवारणं सर्वशत्रुक्षयकरं सदा विजयवर्धनम् आयुष्करं पुष्टिकरं रक्षाकरं यशस्करम् अमराधिपदैश्वर्य ममत्वांशकलापहम्। ईश्वर उवाच। ॐ महासम्मोहिनी देवी सुन्दरी भुवनेश्वरी एकाक्षरी एकमन्त्रे एकाकी लोकनायिका एकरूपा महारूपा स्थूलसूक्ष्मशरीरिणी बीजरूपा महाशक्तिः संग्रामे जयवर्धिनी महारतिर्महाशक्तिर्योगिनी पापनाशिनी अष्टसिद्धिः कलारूपा वैष्णवी भद्रकालिका भक्तिप्रिया महादेवी हरिब्रह्मादिरूपिणी शिवरूपी विष्णुरूपी कालरूपी सुखासिनी पुराणी पुण्यरूपा च पार्वती पुण्यवर्धिनी रुद्राणी पार्वतीन्द्राणी शङ्करार्धशरीरिणी नारायणी महादेवी महिषे सर्वमङ्गला अकारादिक्षकारान्ता ह्यष्टात्रिंशत्कलाधरी सप्तमा त्रिगुणा नारी शरीरोत्पत्तिकारिणी आकल्पान्तकलाव्यापी सृष्टिसंहारकारिणी सर्वशक्तिर्महाशक्तिः शर्वाणी परमेश्वरी हृल्लेखा भुवना देवी महाकविपरायणा इच्छाज्ञानक्रियारूपा अणिमादिगुणाष्टका नमः शिवायै शान्तायै शाङ्करी भुवनेश्वरी वेदवेदाङ्गरूपा च अतिसूक्ष्मा शरीरिणी कालज्ञानी शिवज्ञानी शैवधर्मपरायणा कालान्तरी कालरूपे संज्ञाना प्राणधारिणी खड्गश्रेष्ठा च खट्वाङ्गे त्रिशूलवरधारिणी अरूपा बहुरूपा च नायिका लोकवश्यगा अभया लोकरक्षा च पिनाके नागधारिणी वज्रशक्तिर्महाशक्तिः पाशतोमरधारिणी अष्टादशभुजा देवी हृल्लेखा भुवना तथा खड्गधारी महारूपा सोमसूर्याग्निमध्यगा। एवं शताष्टकं नाम स्तोत्रं रमणभाषितं सर्वपापप्रशमनं सर्वारिष्टनिवारणं सर्वशत्रुक्षयकरं सदा विजयवर्धनम् आयुष्करं पुष्टिकरं रक्षाकरं यशस्करम् अमराधिपदैश्वर्य ममत्वांशकलापहम्। ईश्वर उवाच। ॐ महासम्मोहिनी देवी सुन्दरी भुवनेश्वरी एकाक्षरी एकमन्त्रे एकाकी लोकनायिका एकरूपा महारूपा स्थूलसूक्ष्मशरीरिणी बीजरूपा महाशक्तिः संग्रामे जयवर्धिनी महारतिर्महाशक्तिर्योगिनी पापनाशिनी अष्टसिद्धिः कलारूपा वैष्णवी भद्रकालिका भक्तिप्रिया महादेवी हरिब्रह्मादिरूपिणी शिवरूपी विष्णुरूपी कालरूपी सुखासिनी पुराणी पुण्यरूपा च। पार्वती पुण्यवर्धिनी। रुद्राणी पार्वतीन्द्राणी शङ्करार्धशरीरिणी। नारायणी महादेवी महिषी सर्वमङ्गला। अकारादिक्षकारान्ता ह्यष्टात्रिंशत्कलाधरी। सप्तमा त्रिगुणा नारी शरीरोत्पत्तिकारिणी। आकल्पान्तकलाव्यापी सृष्टिसंहारकारिणी। सर्वशक्तिर्महाशक्तिः शर्वाणी परमेश्वरी। हृल्लेखा भुवना देवी महाकविपरायणा। इच्छाज्ञानक्रियारूपा अणिमादिगुणाष्टका। नमः शिवायै शान्तायै शाङ्करी भुवनेश्वरी। वेदवेदाङ्गरूपा च अतिसूक्ष्मा शरीरिणी। कालज्ञानी शिवज्ञानी शैवधर्मपरायणा। कालान्तरी कालरूपी संज्ञाना प्राणधारिणी। खड्गश्रेष्ठा च खट्वाङ्गी त्रिशूलवरधारिणी। अरूपा बहुरूपा च नायिका लोकवश्यगा। अभया लोकरक्षा च पिनाकी नागधारिणी। वज्रशक्तिर्महाशक्तिः पाशतोमरधारिणी। अष्टादशभुजा देवी हृल्लेखा भुवना तथा। खड्गधारी महारूपा सोमसूर्याग्निमध्यगा। एवं शताष्टकं नाम स्तोत्रं रमणभाषितं। सर्वपापप्रशमनं सर्वारिष्टनिवारणं सर्वशत्रुक्षयकरं सदा विजयवर्धनम्। आयुष्करं पुष्टिकरं रक्षाकरं यशस्करम्। अमरादिपदैश्वर्य ममत्वांशकलापहम्। ईश्वर उवाच। ॐ महासम्मोहिनी देवी सुन्दरी भुवनेश्वरी। एकाक्षरी एकमन्त्रे एकाकी लोकनायिका। एकरूपा महारूपा स्थूलसूक्ष्मशरीरिणी। बीजरूपा महाशक्तिः संग्रामे जयवर्धिनी। महारतिर्महाशक्तिर्योगिनी पापनाशिनी। अष्टसिद्धिः कलारूपा वैष्णवी भद्रकालिका। भक्तिप्रिया महादेवी हरिब्रह्मादिरूपिणी। शिवरूपी विष्णुरूपी कालरूपी सुखासिनी। पुराणी पुण्यरूपा च पार्वती पुण्यवर्धिनी। रुद्राणी पार्वतीन्द्राणी शङ्करार्धशरीरिणी। नारायणी महादेवी महिषी सर्वमङ्गला। अकारादिक्षकारान्ता ह्यष्टात्रिंशत्कलाधरी। सप्तमा त्रिगुणा नारी शरीरोत्पत्तिकारिणी। आकल्पान्तकलाव्यापी सृष्टिसंहारकारिणी। सर्वशक्तिर्महाशक्तिः शर्वाणी परमेश्वरी। हृल्लेखा भुवना देवी महाकविपरायणा। इच्छाज्ञानक्रियारूपा अणिमादिगुणाष्टका। नमः शिवायै शान्तायै शाङ्करी भुवनेश्वरी। वेदवेदाङ्गरूपा च अतिसूक्ष्मा शरीरिणी। कालज्ञानी शिवज्ञानी शैवधर्मपरायणा। कालान्तरी कालरूपी संज्ञाना प्राणधारिणी। खड्गश्रेष्ठा च खट्वाङ्गी त्रिशूलवरधारिणी। अरूपा बहुरूपा च नायिका लोकवश्यगा। अभया लोकरक्षा च पिनाकी नागधारिणी। वज्रशक्तिर्महाशक्तिः पाशतोमरधारिणी। अष्टादशभुजा देवी हृल्लेखा भुवना तथा। खड्गधारी महारूपा सोमसूर्याग्निमध्यगा। एवं शताष्टकं नाम स्तोत्रं रमणभाषितं। सर्वपापप्रशमनं सर्वारिष्टनिवारणं सर्वशत्रुक्षयकरं सदा विजयवर्धनम्। आयुष्करं पुष्टिकरं रक्षाकरं यशस्करम्। अमराधिपदैश्वर्य ममत्वांशकलापहम्। ईश्वर उवाच। ॐ महासम्मोहिनी देवी सुन्दरी भुवनेश्वरी एकाक्षरी एकमन्त्रे एकाकी लोकनायिका। एकरूपा महारूपा स्थूलसूक्ष्मशरीरिणी। बीजरूपा महाशक्तिः संग्रामे जयवर्धिनी। महारतिर्महाशक्तिर्योगिनी पापनाशिनी। अष्टसिद्धिः कलारूपा वैष्णवी भद्रकालिका। भक्तिप्रिया महादेवी हरिब्रह्मादिरूपिणी। शिवरूपी विष्णुरूपी कालरूपी सुखासिनी। पुराणी पुण्यरूपा च पार्वती पुण्यवर्धिनी। रुद्राणी पार्वतीन्द्राणी शङ्करार्धशरीरिणी। नारायणी महादेवी महिषी सर्वमङ्गला। अकारादिक्षकारान्ता ह्यष्टात्रिंशत्कलाधरी। सप्तमा त्रिगुणा नारी शरीरोत्पत्तिकारिणी। आकल्पान्तकलाव्यापी सृष्टिसंहारकारिणी। सर्वशक्तिर्महाशक्तिः शर्वाणी परमेश्वरी। हृल्लेखा भुवना देवी महाकविपरायणा। इच्छाज्ञानक्रियारूपा अणिमादिगुणाष्टका। नमः शिवायै शान्तायै शाङ्करी भुवनेश्वरी। वेदवेदाङ्गरूपा च अतिसूक्ष्मा शरीरिणी। कालज्ञानी शिवज्ञानी शैवधर्मपरायणा। कालान्तरी कालरूपी संज्ञाना प्राणधारिणी। खड्गश्रेष्ठा च खट्वाङ्गी त्रिशूलवरधारिणी। अरूपा बहुरूपा च नायिका लोकवश्यगा। अभया लोकरक्षा च पिनाकी नागधारिणी। वज्रशक्तिर्महाशक्तिः पाशतोमरधारिणी। अष्टादशभुजा देवी हृल्लेखा भुवना तथा। खड्गधारी महारूपा सोमसूर्याग्निमध्यगा। एवं शताष्टकं नाम स्तोत्रं रमणभाषितं। सर्वपापप्रशमनं सर्वारिष्टनिवारणं सर्वशत्रुक्षयकरं सदा विजयवर्धनम्। आयुष्करं पुष्टिकरं रक्षाकरं यशस्करम्। अमराधिपदैश्वर्य ममत्वांशकलापहम्। ईश्वर उवाच। ॐ महासम्मोहिनी देवी सुन्दरी भुवनेश्वरी एकाक्षरी एकमन्त्रे एकाकी लोकनायिका। एकरूपा महारूपा स्थूलसूक्ष्मशरीरिणी। बीजरूपा महाशक्तिः संग्रामे जयवर्धिनी। महारतिर्महाशक्तिर्योगिनी पापनाशिनी। अष्टसिद्धिः कलारूपा वैष्णवी भद्रकालिका। भक्तिप्रिया महादेवी हरिब्रह्मादिरूपिणी शिवरूपी विष्णुरूपी कालरूपी सुखासिनी पुराणी पुण्यरूपा च पार्वती पुण्यवर्धिनी रुद्राणी पार्वतीन्द्राणी शङ्करार्धशरीरिणी नारायणी महादेवी महिषी सर्वमङ्गला अकारादिक्षकारान्ता ह्यष्टात्रिंशत्कलाधरी सप्तमा त्रिगुणा नारी शरीरोत्पत्तिकारिणी आकल्पान्तकलाव्यापी सृष्टिसंहारकारिणी सर्वशक्तिर्महाशक्तिः शर्वाणी परमेश्वरी हृल्लेखा भुवना देवी महाकविपरायणा इच्छाज्ञानक्रियारूपा अणिमादिगुणाष्टका नमः शिवायै शान्तायै शाङ्करी भुवनेश्वरी वेदवेदाङ्गरूपा च अतिसूक्ष्मा शरीरिणी कालज्ञानी शिवज्ञानी शैवधर्मपरायणा कालान्तरी कालरूपी संज्ञाना प्राणधारिणी खड्गश्रेष्ठा च खट्वाङ्गी त्रिशूलवरधारिणी अरूपा बहुरूपा च नायिका लोकवश्यगा अभया लोकरक्षा च पिनाकी नागधारिणी वज्रशक्तिर्महाशक्तिः पाशतोमरधारिणी अष्टादशभुजा देवी हृल्लेखा भुवना तथा खड्गधारी महारूपा सोमसूर्याग्निमध्यगा। एवं शताष्टकं नाम स्तोत्रं रमणभाषितं सर्वपापप्रशमनं सर्वारिष्टनिवारणं सर्वशत्रुक्षयकरं सदा विजयवर्धनम् आयुष्करं पुष्टिकरं रक्षाकरं यशस्करम् अमराधिपदैश्वर्य ममत्वांशकलापहं श्रीरुद्रयामले तन्त्रे श्रीभुवनेश्वरी अष्टोत्तरशतनाम स्तोत्रं श्रीभुवनेश्वरी देव्यार्पणमस्तु। ॐ श्रीभुवनेश्वरी देव्यै नमः।